इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। संसदः प्रावृट्सत्रम् अग्रिममासस्य 21 दिनाङ्कात् समारप्स्यते। संसदीय कार्यमन्त्रिणा किरेण रिजिजू इत्यमुना प्रोदीरितं यत् प्रशासनं दिल्ली उच्चन्यायालयस्य पूर्वन्यायाधीशं यशवन्तवर्माणं विरुध्य महाभियोगप्रस्तावस्य आनयनार्थं राजनीतिकदलानां सामान्यसहमत्यै कार्यं कुर्वदस्ति। प्रधानमन्त्री नरेन्द्रमोदी तथा ऑस्ट्रेलिया देशस्य उपप्रधानमन्त्री रक्षामन्त्री रिचर्ड मार्लेसः इत्येतौ अद्य भारत ऑस्ट्रेलिया देशयोः मध्ये व्यापक सामरिक सहभागिताम् इतोप्यधिकं सुदृढयितुं विचाराणाम् आदानप्रदानं कृतवन्तौ। भारतेन एशियाई विकास वित्तालयाः पाकिस्तानस्य वित्तीय सहायता प्रदानेन संसाधनानां दुरुपयोगः भविष्यतीति सञ्चेतिताः। असम राज्ये जलाप्लावेन 21 जनपदेषु 30,000 षड्लक्षाधिकाः जनाः प्रभाविताः। अपि च 25,200 नॉर्वे चतुरङ्गक्रीडायां भारतीयक्रीडकः अर्जुन एरेगैसी इत्येषः गतरात्रौ अमेरिकीय क्रीडकं फैबियानो कारुआना इत्यमुं पराजित्य अष्टमे चक्रे विजितवान्। अथ वार्ताः विशदीकृत्य। अद्य प्रशासनेन आगामी मासस्य 21 दिनाङ्कात् आरभ्यमाणस्य संसदः प्रावृट्सत्रस्य सूचना प्रसारिता। एतत् विपक्षिदलानाम् अनुरोधेन सिन्दूराभियानमधिकृत्य चर्चायै संसदः विशिष्टसत्रम् आहूतमस्ति। नवदिल्ल्यां वार्ताहरैः सह वार्तालापं कुर्वन् संसदीय कार्यमन्त्री किरेण रिजिजुः अवदत् यत् अस्य सत्रस्य समापनम् अगस्तमासस्य 12 दिनाङ्के भविष्यति। पहलगामे जाते आतङ्क्याक्रमणे 25 भारतीयाः, एकः नेपाली नागरिकः च मृतः। तदनन्तरं भारतेन आरब्धस्य सिन्दूराभियानस्य अनन्तरम् एतत् प्रथमं संसदसत्रं भविष्यति। भारतीय सशस्त्रसेनायाः प्रतीकारात्मककार्याणि पाकिस्तानेन अधिकृत जम्मूकश्मीरे च आतङ्कस्थलेषु प्रहारं कृत्वा शततोप्यधिकाः आतङ्कवादिनः मारिताः आसन्। पहलगामातङ्क्याक्रमणस्य अनन्तरं विभिन्नराजनैतिकदलानां नेतॄणाम् उपस्थितौ सर्वदलीयोपवेशनमपि सर्वकारेण आयोजितम् आसीत्। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां केन्द्रीयमन्त्रिपरिषदः उपवेशनस्य अध्यक्षतां कुर्वन्नस्ति। पहलगामे आतङ्क्याक्रमण सिन्दूराभियानयोः अनन्तरम् इदं प्रथमम् उपवेशनमस्ति। संसदीय कार्यमन्त्रिणा किरेण रिजिजुः इत्यमुना प्रोदीरितं यत् प्रशासनं दिल्ली उच्चन्यायालयस्य पूर्वन्यायाधीशं यशवन्तवर्माणं विरुध्य महाभियोगप्रस्तावस्य आनयनार्थं राजनीतिकदलानां सामान्यसहमत्यै कार्यं कुर्वदस्ति। In this matter, there is no scope for taking a political stance by each party. The matter is very serious and it is extremely important for the nation. So when we discuss about corruption, whether it's corruption in judiciary or anywhere, it has to be taken in best consideration of the nation. We are not going to have a partisan view on that. प्रधानमन्त्री नरेन्द्रमोदी तथा ऑस्ट्रेलिया देशस्य उपप्रधानमन्त्री रक्षामन्त्री रिचर्ड मार्लेसः इत्येतौ अद्य भारत ऑस्ट्रेलिया देशयोः मध्ये व्यापक सामरिक सहभागिताम् इतोप्यधिकं सुदृढयितुं विचाराणाम् आदानप्रदानं कृतवन्तौ। ऑस्ट्रेलिया देशस्य उपप्रधानमन्त्री अद्य अपराह्णे नवदिल्ल्यां प्रधानमन्त्रिणं मोदिनं मिलित्वा अतिसीम्नि आतङ्कवादविरुद्धं भारतस्य युद्धे स्वदेशस्य समर्थनं प्रदत्तवान्। उभौ नेतारौ रक्षा, औद्योगिकसहकार्यम्, आपूर्तिशृङ्खला, महत्त्वपूर्णखनिजाः, प्रौद्योगिकी इत्यादिषु प्रमुखक्षेत्रेषु सहकार्यं वर्धयितुं महत्त्वं रेखाङ्कितवन्तौ। तौ पुनः पुष्टिं कृतवन्तौ यत् स्थिरस्य, सुरक्षितस्य, समृद्धस्य च हिन्दप्रशान्तयोः दृष्टिकोणयोः द्विपक्षीयसहकार्याणां मार्गदर्शनं निरन्तरं क्रियते। सद्य एव संघीयनिर्वाचने ऑस्ट्रेलिया देशस्य लेबर पार्टी इति दलस्य ऐतिहासिकविजयाय प्रधानमन्त्री मोदी तस्य अभिनन्दनं कृतवान्। अस्य वर्षस्यान्ते भारते आयोक्ष्यमाणाय
वार्षिक शिखर सम्मेलनाय सह ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणं एन्थोनी एल्बनीज़ इत्यस्मै आमन्त्रितवान्। अद्य भाजपादलेन सिन्दूराभियानस्य कथितालोचनायै कांग्रेसदलस्य वरिष्ठनेतुः राहुल गान्धिनः उपरि लक्ष्यं साधितम्। नवदिल्ल्यां वार्ताहरान् सम्बोधयन् भाजपा प्रवक्ता सुधांशु त्रिवेदी इत्येषः प्रोक्तवान् यत् येन प्रकारेण राहुल गान्धिना सशस्त्रबलानां सफलतायाः तुलना आत्मसमर्पणेन सह कृता तेन तेषां शौर्यस्य बलिदानस्य च स्पष्टापमानं प्रत्यक्षीभवति। तेन कांग्रेसदलस्योपरि प्रश्नोत्थापयता कथितं यत् 26/11 मुम्बई आक्रमणानन्तरं यूपीए सर्वकारेण कथितमासीत् यत् पाकिस्तानेन सह समग्रवार्ता आतंकवादी गतिविधिभिः नैव प्रभावितो भविष्यति। राहुल गांधी जी ने जिस प्रकार से हमारी सेना के द्वारा दिखाए गए अप्रतिम शौर्य और सेना के अधिकारियों द्वारा, जिसमें डायरेक्टर जनरल मिलिट्री ऑपरेशन, डायरेक्टर जनरल एयर ऑपरेशन, डायरेक्टर जनरल नेवी ऑपरेशंस, उन्होंने जिस तरीके से ऑपरेशन सिंदूर की सफलता का विवरण दिया है, उसको सरेंडर से तुलना करना ये दर्शाता है कि ये मानसिकता कितनी रोगी और कितनी खतरनाक हो। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। भारतेन एशियाई विकास वित्तालयाः पाकिस्तानाय वित्तीयसहायता प्रदानेन संसाधनानां दुरुपयोगः भविष्यतीति सञ्चेतिताः। सूत्रानुसारं भारतेन एडीबी संसाधनानां सम्भावित दुरुपयोगविषये गहनचिन्ता प्रकटिता। भारतेन एतत् प्रकाशितं यत् सकलान्तरिकोपादानत्वेन पाकिस्तानस्य करसङ्ग्रहः 18अधिक-2000 वित्तीयवर्षे 13.0 अपचीय 23अधिक-2000 वित्तीयवर्षे 9.2% समभवत्। नवदिल्ली इत्यनेन पाकिस्तानस्य वर्तमानशासनप्रणालीमालक्ष्य आपत्तिः प्रकटीकृता। असम राज्ये जलाप्लावेन 21 जनपदेषु 30,000,000-6,00,000 जनाः प्रभाविताः। सहैव राज्ये मृतकानां संख्या समेध्य 12 समभवत्। विगतेषु 24 होरासु राज्ये जलाप्लावेन 6 जनाः मृत्युमुपगताः। सहैव राज्ये 15 ग्रामाः जलाप्लावेन प्रभाविताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां केन्द्रीयमन्त्रिपरिषदः उपवेशनस्य आध्यक्षं विधास्यति। प्रधानमन्त्री नरेन्द्र मोदी अस्य मासस्य 6 दिनाङ्के जम्मूकश्मीरस्य यात्रां करिष्यति। अत्रावसरे सः 140,000,000,000-कोटिरूप्यतोप्यधिकाः विकासपरियोजनाः राष्ट्राय समर्पयिष्यति। क्षेत्रे सम्पर्कसमेधनार्थं प्रधानमन्त्री चेनाब रेलसेतोः अंजी सेतोश्च उद्घाटनं विधास्यति। रक्षामन्त्री राजनाथसिंहः सहैव ऑस्ट्रेलियायाः उपप्रधानमन्त्री रक्षामन्त्री रिचर्ड मार्लेसः इत्यनयोः मध्ये अद्य नवदिल्ल्याम् उपवेशनं समभवत्। उपवेशनावधौ ऑस्ट्रेलियादेशस्य उपप्रधानमन्त्रिणा आतङ्कवादं विरुध्य भारतेन सह ऐक्यं प्रकटितवान्। तेन सबलं प्रोक्तं यत् भारत ऑस्ट्रेलियादेशौ रक्षा समुद्री सुरक्षाप्रकरणेषु च परस्परसहयोगिनौ स्तः। Condolences to India for all of those who were lost in Pahalgam terrorist attack. We want to make clear that Australia stands with India and all countries in combating terrorism. We acknowledge and we welcome the stoppage in military activity. We see this as an act of Indian leadership. But we will continue to work with India as we combat terrorism in all its forms. अद्यारब्धायां वार्षिकपञ्चदिवसीय हजयात्रायां भारतं समेत्य विश्वस्य प्रायः 18 लक्षाधिकाः तीर्थयात्रिणः सऊदी अरबदेशस्य मीनानगरे सम्प्राप्स्यन्ति। 25-अधिक-2000 नॉर्वे चतुरङ्गक्रीडायां भारतीयक्रीडकः अर्जुन एरिगेसी इत्येषः गतरात्रौ अमेरिकीयक्रीडकं फेबियानो कारुआना इत्यमुं पराजित्य 8मे चक्रे विजितवान् इति वार्ताः।